श्रीमत्परमहंस परिव्राजकाचार्यवर्या पदवाक्य प्रमाण भाराभारपारेण यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान योगानुष्ठान निष्ठा तपश्चक्रवर्ती अनाद्य विच्छिन्न श्री शंकराचार्य गुरु परंपरा प्राप्ता षड्दर्शन स्थापनाचार्या व्याख्यान सिंहासनाधीश्वरा सकल निगमागमसार हृदया सांख्यत्रय प्रतिपादका वैदिक मार्ग प्रवर्तका सर्वतंत्र स्वतंत्रा आदिराजधानी विद्यानगर महाराजधानी कर्नाटक सिंहासन प्रतिष्ठापनाचार्या श्रीमद्राजाधिराज गुरो भूमण्डलाचार्या ऋष्यशृङ्गपुरवराधेश्वरा तुङ्गभद्रातीरवासी श्रीमद्विद्याशङ्कर पादपद्माराधका श्रीमज्जगद्गुरो श्रीमदभिनव विद्यातीर्थ महास्वामि गुरु करकमल सञ्जाता श्रीमज्जगद्गुरो श्रीभारती तीर्थ महास्वामिना तत्करकमल सञ्जाता श्रीमज्जगद्गुरो श्री विधुशेखर भारती महास्वामिनाञ्च शरणारविन्दयोः साष्टाङ्ग प्रणामान् समर्पयामः। यो वेदादोस्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः।